Yes, she is already ready. Hare Krishna. Hare Krishna. We are learning Srimad Bhagavatam, and in that Prahalada Stuti, 7th canto, 9th chapter. Today we will learn from the 29th shloka onwards. All of you repeat after me. Om Namo Bhagavate Vasudevaya. ॐ नमो भगवते वासुदेवाय Mat Prana Rakshanam Ananta Pituhu Vadaha Cha Manye Svabhritya Rishivakyam Rutam Vidhatum Khadgam Pragruhya Yat Avochat Asat Viditsuhu Tvam Ishvaraha Mat Aparaha Avatu Kam Harami. Let us see the translation. Prahlada continues, My Lord, O unlimited reservoir of transcendental qualities, you have killed my father Hiranyakashipu and saved me from his sword. He had said very angrily, If there is any supreme controller other than me, let him save you. I shall now sever your head from your body. Therefore, I think that both in saving me and in killing him, you have acted just to prove true the words of your devotee. There is no other cause. Hare Krishna. Let us learn the shloka first in the prose mode. Each line will be repeated twice. Mat prana rakshanam ananta pitur vadascha. Mat prana rakshanam ananta pitur vadascha. Manye swabhritya rishivakyam ritam vidhatum. Manye swabhritya rishivakyam ritam vidhatum. As far as possible, Swabhritya Rishivakyam chant together because there is hyphen. It is as good as one word. Khadgam Prahruya Yad Avachod Asat Vidatu Viditsuhu. विद्युत्सुस लिखा है, विद्युत्सुहु बोलना है. ओके. खड्गम प्रहृय यद अवोचत असत विदित्सुहु. त्वाम ईश्वरो मद अपरोवतु कम हरामि. मद अपरोवतु एक साथ बोलना है.
त्वाम ईश्वरो मद अपरोवतु कम हरामि। त्वाम् ईश्वरो मत्परोवतुकं हरामि। अभी दो लाइन। मत प्राण रक्षणम अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषि वाक्यम ऋतं विधातुम। मत प्राण रक्षणम अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषि वाक्यम ऋतं विधातुम। मत प्राण रक्षणम् अनंत पितुर्वधश्च विधातुम्। खड्गं प्रगृह्य यद अवोचत असद्विदित्सुः त्वाम् ईश्वरो मद अपरो वातुकं हरामि। हरामि। One more time. खड्गं प्रगृह्य यद अवोचत असद्विदित्सुः त्वाम् ईश्वरो मद अपरोवतु कम हरामि। खड्गं प्रगृह्य त्वाम् ईश्वरो मदपरोवतु हरामि। पूरा श्लोक ध्यान से सुनकर दोहराना। मत प्राण रक्षणम अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषि वाक्यम ऋतं विधातुम। खड्गं प्रगृह्य यद अवोचत असद्विदुत्सुः त्वाम् ईश्वरो मद अपरोवतु कम हरामि। मत प्राण अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषि वाक्यं ईश्वरो मदपरोवतुकं हरामि। One more time. मत प्राण रक्षणम अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषि वाक्यम ऋतं विधातुम। खड्गं प्रगृह्य यद अवोचत असद्विदुत्सुः त्वाम् ईश्वरो मद अपरोवतु कम हरामि। मत प्राण रक्षणम् अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषि वाक्यं ऋतं यद् अवोच असद्विदुत्सुः ईश्वरो मदपरोवतुकं हरामि। अभी हर एक लाइन ट्यून में बोलेंगे, अच्छा सुनकर अच्छे से दोहराना। मत प्राण रक्षणम अनंत पितुर्वधश्च मत प्राण रक्षणम् अनंत पितुर्वधश्च मत प्राण रक्षणम अनंत पितुर्वधश्च मत प्राण रक्षणम् अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषि वाक्यं ऋतं विधातुम्। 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 खड्गं प्रगृह्य यद अवोचत असद्विदुत्सुः खड्गं प्रगृह्य
खड्गं प्रगृह्य यत् अवोचत् असद्विदित्सुः सम्प्राग्रह्यत् अवचत् त्वाम् ईश्वरो मत् अपरोवतु कं हरामि स्वामीश्वरो वदतु हरामि त्वाम् ईश्वरो मत् अपरोवतु कं हरामि त्वामीश्वरो अभी दो लाइन मत्प्राणरक्षणम् अनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यं मृतं विधातुम् मत्प्राणरक्षणम् अनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यं मृतं विधातुम् खड्गं प्रगृह्य यत् अवोचत् असद्विजुत्सुः त्वाम् ईश्वरो मत् अपरोवतु कं हरामि खड्गं प्रगृह्य यत् अवोचत् असद्विजुत्सुः त्वाम् ईश्वरो मत् अपरोवतु कं हरामि पूरा श्लोक ध्यान से सुनकर दोहराना मत्प्राणरक्षणम् अनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यं मृतं विधातुम् खड्गं प्रगृह्य यत् अवोचत् असद्विजुत्सुः त्वाम् ईश्वरो मत् अपरोवतु कं हरामि One more time. मत्प्राणरक्षणम् अनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यं मृतं विधातुम् खड्गं प्रगृह्य यत् अवोचत् असद्विदित्सुः त्वाम् ईश्वरो मत् अपरोवतु कं हरामि Hare Krishna. Next verse, text 30. इंडिविजुअल वर्ड्स देखेंगे पहले ये कहा त्वम एव जगत एतम अमुष्य यत् त्वम आदि अंतयोः पृथक्
अवस्यसि अवस्यसि मध्यतः च मध्यतः च सृष्ट्वा दृष्ट्वा गुणव्यतिकरम् गुणव्यतिकरम् निज मायया निजमायया इदं इदं नाना इव नाना इव तैः तैः अवसितः अवसितः तत् तत् अनुप्रविष्टः. अनुप्रविष्टः. ट्रांसलेशन देखेंगे. Prahlada continues, my dear Lord, you alone manifest yourself as the entire cosmic manifestation. For you existed before the creation, you exist after the annihilation, and you are the maintainer between the beginning and the end. All this is done by your external energy through actions and reactions of the three modes of material nature. Therefore, whatever exists externally and internally is you alone. Let us learn the shloka in the prose mode, first line by line. Ekastvam eva jagad etam amushya yatvam. एकस्त्वम् एव जगन्मुष्य एकस्त्वं एव जगत् एतम् अमुष्य यत्त्वम्. एकस्त्वम् एव जगन्मुष्य आद्यन्तयो पृथक् अवस्यसि मध्यतश्च. आद्यन्तयो पृथक् अवस्यसि मध्यतश्च. दृष्ट्वा गुणव्यतिकरं निज माययेदम्. दृष्ट्वा दृष्ट्वा गुणव्यतिकरं निज माययेदम्. दृष्ट्वा गुणव्यतिकरं निज माययेदम्. नानेव तैर् अवसितस्तद् अनुप्रविष्टः. नानेव तैर् अवसितस्तद् अनुप्रविष्टः. दो लाइन ध्यान से सुनकर दोहराना. एकस्त्वं एव जगत् एतम् अमुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च. One more time. एकस्त्वमेव जगत् एतम् अमुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च. दृष्ट्वा गुणव्यतिकरं निज माययेदम्
नानेव तैर् अवसितस्तत् अनुप्रविष्टः गुणव्यतिकरं निजमाययेदं नानेव प्रविष्टः सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अनुप्रविष्टः दृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव पूरा श्लोक एकस्त्वम् एव जगत् एतम् अमुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च दृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अनुप्रविष्टः एकस्त्वम् एव पश्यसि गुणव्यतिकरं एकस्त्वम् एव जगत् एतम् अमुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अनुप्रविष्टः एकस्त्वम् एव जगदेकम् अमुष्य आद्यन्तः पश्यसि सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अभी ट्यून में लाइन बाय लाइन सीखेंगे एकस्त्वम् एव जगत् एतममुष्य यत्त्वम् एकस्त्वमेव एकस्त्वम् एव जगदेतम् अमुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च आद्यन्तयो पृथक् अवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदम् सृष्ट्वा गुणव्यतिकरं निजमाययेदम् नानेव तैरवसितस्तत् अनुप्रविष्टः नानेव तैरवसितस्तत् अनुप्रविष्टः दो लाइन एकस्त्वमेव जगत् एतममुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च एकस्त्वमेव जगत् एतममुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च
एकस्त्वमेव जगदेतस्य अत्यन्तं मृत्योर्भृतो पश्यसि पश्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव अवसितस्तत् अनुप्रविष्टः सृष्ट्वा गुणव्यतिकरं निजमाययेदं नेव तैरवसितस्तदनुप्रविष्टः सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अनुप्रविष्टः सृष्ट्वा गुणव्यतिकरं निजमाययेदं नेव तैरवसितस्तदनुप्रविष्टः। पूरा श्लोक ध्यान से सुनकर दोहराना। एकस्त्वम् एव जगदेतममुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अनुप्रविष्टः एकस्त्वमेव जगदेतममुष्य यत्त्वम् आद्यन्तयो पृथक् गुणव्यतिकरं निजमाययेदं One more time. एकस्त्वम् एव जगदेतममुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अनुप्रविष्टः एकस्त्वमेव जगदेतममुष्य यत्त्वम् गुणव्यतिकरं आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा, ध्यान से सुनना। 29 and 30। श्लोका नंबर 29। मत् प्राणरक्षणम् अनंत पितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यं मृतं विधातुम् खड्गं प्रगृह्य यत् अवोचत् असद्विजुत्सुः त्वाम् ईश्वरो मत् अपरोवतु कं हरामि। श्लोका 30। एकस्त्वम् एव जगदेतम् अमुष्य यत्त्वम् आद्यन्तयो पृथक् अवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तत् अनुप्रविष्टः। All of you repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama